वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते प्रथमतः सर्वेभ्यः स्वागतं व्याहरामि। अहं एसएलपी आञ्जनेय शर्मा। अद्य प्रत्ययग्रहणे च पञ्चम्याः इति परिभाषाम् अध्यापयामि। आदौ अद्य पाठस्य मुख्याः अंशाः: अवतरणिका ग्रंथ विचारः, परिभाषार्थः, परिभाषार्थस्य लक्ष्येषु समन्वयः, येन विधिस्तदन्तस्य इति सूत्रे भाष्ये वचनरूपेण पठिता एषा परिभाषा इत्येवमादयः अंशाः। संदर्भानुसारेण अन्याः अपि अंशाः तत्र प्रतिपाद्यन्ते। आदौ अद्यतन परिभाषा व्याख्याने प्रवेशात् प्राक् पूर्वपाठस्य परिचयं किञ्चित् ददामि। पूर्वं प्रत्ययग्रहणे यस्मात् स विहितस्तदादेस्तदन्तस्य ग्रहणम् इति परिभाषा अस्माभिः अधीता। यत्र प्रत्ययस्य ग्रहणं तत्र यस्मात् सः प्रत्ययो विहितः, यस्मात् प्रत्ययो विहितः तदादेः तत्प्रत्ययान्तस्य च ग्रहणं भवति इति तया परिभाषया बोधितः। इत्युक्ते ययोश्च इत्यादौ प्रत्ययग्रहणं यै इति प्रत्ययग्रहणम् अस्ति। अतः यै इ प्रत्ययाभ्यां यै इ प्रत्ययौ यस्माद्विहितौ तदादेः यै इ प्रत्ययान्तस्य शब्दस्वरूपस्य ग्रहणं भवति। तथा च यै इ प्रत्यय विधानावध्यादेः ययन्तात् शब्दस्वरूपात् फट् प्रत्ययो भवति। तेन गार्गीयायणः, दाक्षायणः इत्यादि रूपाणि भवन्ति इति अस्माभिः ज्ञातम्। तत्र अन्योप्यंशः ज्ञातः। तदाद्यंशः अस्यां परिभाषायां तदादि इति एकोंशः, तदन्तस्य इति अपरः अंशः, उभयोः संयोगशिष्टत्वं नास्ति। अतः कदाचित् तदादेः इत्यंशमात्रम् उपतिष्ठते, कदाचित् तदन्त मात्रमपि उपतिष्ठते संयोगशिष्टत्वाभावात्। परन्तु तत्र तदाद्यंशः यस्मात् प्रत्ययविधिस्तदादि प्रत्ययेङ्गम् इति सूत्रे यस्मात् प्रत्ययविधिस्तदादि प्रत्यये इति विभक्तवाक्येन सिद्धः, तदाद्यंशः सिद्धः। अनन्तरं सूत्रे निर्दिष्ट प्रत्ययस्य शब्दस्वरूप विशेषणत्वेन येन विधिस्तदन्तस्य इति सूत्रेण तदन्तविधौ तदन्तांशः सिद्ध्यति। तथा च सा परिभाषा यस्मात् प्रत्ययविधिस्तदादि प्रत्ययेङ्गम् इति सूत्रे विभक्तवाक्येन सिद्ध तदाद्यंशस्य येन विधिस्तदन्तस्य इति सूत्रेण शब्दस्वरूप विशेष्यक प्रत्यय विशेषणक तदन्तांशस्य च मेलनेन सिद्धा सा परिभाषा इति अस्माभिः पूर्वत्र ज्ञातम्। इदानीम् एषा परिभाषा पुनः परिभाषेन्दुशेखरे ग्रन्थकारेण एवं अवतारिता। अस्याः परिभाषायाः अवतरणम् एवं दत्तं परिभाषेन्दुशेखरे। येन विधीति सूत्रे भाष्ये
प्रत्ययग्रहण परिभाषा घटक तदन्तांशस्य अपवादः पठ्यते प्रत्ययग्रहणे च पंचम्याः इति। तत्र अपवादः पठ्यते इत्यत्र अपवादशब्दस्य निषेधः इत्यर्थः। तत्र प्रत्ययग्रहण परिभाषा घटक तदन्तांशस्य निषेधार्थम् एषा परिभाषा तत्र अवतारिता इति अवतरणिकायाः सामान्यतः अर्थः ज्ञायते। परन्तु एवम् अवतरणे सत्यपि अन्य परिभाषास्थले इव अस्माभिः अत्र अवतरणम् एवम् अपि कर्तुं शक्यते। यदि प्रत्ययग्रहणे यस्मात् सविहितस्तदादेस्तदन्तस्य ग्रहणम् इति परिभाषा स्वीक्रियते तदा रदाभ्यां निष्ठातो नः पूर्वस्य च दः इति सूत्रे एवं इत्यादि सूत्रेषु केषुचित् दोषः प्रसज्यते। कथमिति चेत् तत्र निष्ठातः इत्यत्र निष्ठा इति प्रत्ययग्रहणम् अस्ति। अत्र एका व्याख्यातृभिः उच्यते निष्ठातः इति समासः इति केचन वदन्ति। निष्ठा इति लुप्तषष्ठीकं पदं निष्ठायाः तकारः इति अन्वयः कर्तव्यः इति अन्ये केचन वदन्ति। भवतु यथा कथञ्चित् वा भवतु, निष्ठा इति तु प्रत्ययग्रहणम्। तथा च प्रत्ययग्रहणे यस्मात् सविहितस्तदादेस्तदन्तस्य ग्रहणम् इति परिभाषया निष्ठापदेन तदादि तदन्तांशयोः उभयोः स्वीकारे अर्थः एवं भवति। निष्ठान्त तदादेः अवयवः यः तकारः रेफदकाराभ्यां परीभूतः तस्य नकारादेशः स्यात् इति। तत्र वस्तुतः उदाहरणं तु भिन्नं छिन्नम् इत्यादि। वस्तुतः उदाहरणम् इत्युक्ते सामान्यतः अस्य सूत्रस्य अर्थः पूर्वोक्तरीत्या न भवति। रेफदकाराभ्यां परीभूतः यः निष्ठाप्रत्ययः तदवयवः यः तकारः तस्य नकारादेशः स्यात् पूर्वस्य दकारस्य च नकारः इति अर्थः। तथा च भिन्नं छिन्नम् इत्यादीनि उदाहरणानि भिद् धातोः निष्ठाप्रत्यये अर्थात कत प्रत्यये ककारस्य इत्संज्ञायां लोपे च भिद् त इति स्थिते अत्र दकारात् परीभूतः निष्ठाप्रत्ययः तत्र तकारस्य पूर्वदकारस्य च नकारादेशे भिन्न छिन्न इत्यादीनि रूपाणि भवन्ति इति स्थितिः। भिन्न छिन्न इत्यादीनि रूपाणि भवन्ति इति स्थितिः। परन्तु प्रत्ययग्रहण परिभाषा स्वीकारे निष्ठापदेन निष्ठान्त तदादेः उपस्थितौ रेफदकाराभ्यां परीभूतः निष्ठान्त तदादेः अवयवः यः तकारः तस्य नकारादेशः स्यात् पूर्वस्य दस्य च नकारादेशो भवति इत्यर्थः सिद्ध्यति। तथा च दृशत्तीर्णः परिषत्तीर्णः इत्यादौ धातुतकारस्य ततः पूर्वस्य दृशच्छब्दावयवदकारस्यापि नकारादेशः प्राप्नोति। कथमिति चेत् इदानीं तृ प्लवनतरणयोः इति धातोः निष्ठाप्रत्यये तृ त इति स्थिते रूटयिद्धातोः इति सूत्रेण ऋकारस्य इकारे रपरत्वे तिर् त
इति स्थिते हलिच इति सूत्रेण दीर्घे तीर् त इति जाते इदानीं रदाभ्यां निष्ठातो न पूर्वस्य जदः इति सूत्रेण तकारस्य नकारे दकारस्य तीर् इत्यत्र दकारः नास्ति किन्तु रेफ एव अतः रेफाप्रस्य तकारस्य नकारे तीर्णः इति भवति परन्तु दृषदं तीर्णः इति इत्यादि विग्रहे दृषतीर्ण इति समासे इदानीं एतत् पद संस्कार पक्षे दृषद तीर् ता इति स्थिते निष्ठान्त तदादिः इत्युक्ते तीर् ता इति निष्ठान्त तदादिः तदवयवः तकारः इत्युक्ते धातु संबंधी तकारोपि भवति प्रत्यय संबंधी तकारोपि भवति प्रत्यय संबंधी तकारः धातुगत रेफात्तरः धातु संबंधी तकारस्तु दृषद् इति शब्दे दकारात् परः अतश्च उभयोः अपि तकारयोः नकारे दृषद् इत्यत्र दकारस्य अपि नकारे किमपि दृशन्नेर्णः इत्यादि किमपि अनिष्टरूपं स्यात् दृशत्तीर्णः इति इष्टरूपं न स्यात् एवं परिषत्तीर्णः इत्यत्रापि अतः प्रत्ययग्रहण परिभाषा स्वीकारे एवं दोषा दृशत्तीर्णः परिषत्तीर्णः इत्यादि न सिद्ध्यति इति शंका जायते तादृश शंका समाधानाय प्रत्ययग्रहणे च पंचम्याः इति परिभाषा अवतारिता इत्यपि वक्तुं शक्यते अन्य परिभाषा स्थले इव इदानीं प्रत्ययग्रहणे च पंचम्याः इति परिभाषा स्वीकारेण अत्र दोषः वार्यते इति अस्माभिः ज्ञातव्यम् ततः प्राक् प्रत्ययग्रहणे च पंचम्याः इति परिभाषा कुत्र भाष्ये कस्मिन् सन्दर्भे पठिता इति किञ्चित् ज्ञातव्यं तथा सत्येव अस्माकं संपूर्णतया परिभाषार्थः ज्ञातुं शक्यते येन विधिस्तदन्तस्य इति सूत्रेण तदन्तविधिः बोध्यते खलु तत्र तदन्तविधेः प्रयोजनं कुत्र कुत्र अस्ति इति निरूपणावसरे बहूनि अन्यानि प्रयोजनानि प्रतिपादितानि अनन्तरं प्रत्ययग्रहणञ्च अपञ्चम्याः इति एकं प्रयोजनं प्रतिपादितम् तत्र प्रत्ययग्रहणञ्च अपञ्चम्याः इति प्रत्ययग्रहणं तदन्तविधिं प्राप्नोति प्रत्ययग्रहणं तदन्तविधिं प्रयोजयति अपञ्चम्याः पंचम्यन्तात्परतया यत् प्रत्ययग्रहणं वर्तते तद् भिन्नं प्रत्ययग्रहणं तदन्तविधिं प्रयोजयति तत्र पंचम्यन्तात्परतया प्रत्ययग्रहणं यत्र भवति तत्र तु प्रत्ययग्रहणं तदन्तविधिं न प्रयोजयति इति तस्य अर्थः प्रत्ययग्रहणञ्च अपञ्चम्याः इति तत्र यत्र पंचम्यन्तात्परः प्रत्ययः कार्यान्तरविधानाय अनूद्यते तत्र तदन्तविधिः न इति फलति इति अन्ततः तस्याः भावः तत्र एवं भावः परिभाषेन्दुशेखरे मूले एव दत्तः तत्र कार्यान्तरविधानाय पंचम्यन्तात्परः प्रत्ययः कार्यान्तरविधानाय परिगृह्यते इत्युक्ते तत्र अनूद्यते इत्यर्थः तत्र पंचम्यन्तात्परप्रत्यय परप्रत्ययः तदन्तविधिं न प्रयोजयति तदन्तविधिं
न स्वीकरोति पंचम्यन्तात् परः नास्ति चेत् प्रत्ययग्रहणं तदन्तविधिं स्वीकरोति प्राप्नोत्येव यथा ययोश्च इत्यादौ पूर्वमुक्तः एव ययोः इति प्रत्ययग्रहणं पंचम्यन्तात् परतया नास्ति अतः तत्र तदन्तविधिः भवति ययन्तात् इयन्ताच्च प्रातिपदिकात् फट् प्रत्ययो भवति इत्यर्थः तत्र सिद्ध्यति अतश्च अत्र प्रत्ययग्रहणं च पंचम्याः इति वार्तिके अपञ्चम्याः इत्यनेन अथवा संपूर्ण परिभाषया वा सिद्धा एषा परिभाषा परन्तु अत्र प्रत्ययग्रहणं च अपञ्चम्याः इति वर्तते परिभाषायां तु प्रत्ययग्रहणे च अपञ्चम्याः इति वर्तते प्रत्ययग्रहणे यदि अस्मत् परिभाषेन्दुशेखरस्थ परिभाषा दृष्ट्या अर्थः यदि वक्तव्यः प्रत्ययग्रहणे पंचम्यन्तात् परतया गृह्यमाणे तदन्तविधिः न भवति अपञ्चम्याः इत्यत्र यदि प्रसज्यप्रतिषेधतया व्याख्यानं क्रियते तदा पंचम्यन्तात् परतया यत्र प्रत्ययग्रहणं तत्र तदन्तविधिः न भवति येन विधिस्तदन्तस्य इति सूत्रेण तदन्तविधिः न भवति तथा च रदाभ्यां निष्ठातो नः पूर्वस्य च दः इति सूत्रे निष्ठा इति प्रत्ययः रदाभ्याम् इति पंचम्यन्तात् परतया गृहीतः अतः तत्र तदन्तविधिः न भवति तत्र शब्दस्वरूपम् अध्याहृत्य तस्य निष्ठा इति विशेषणं कृत्वा निष्ठान्तम् इति अर्थः न स्वीक्रियते केवलं निष्ठा इत्युक्ते केवलं स्वरूपस्य ग्रहणं निष्ठा तत्तवतु प्रत्ययौ इति तावन्मात्रमेव अर्थः स्वीकार्यः तथा च एवं स्वीक्रियते इदानीं रेफदकाराभ्यां रदाभ्यां निष्ठातो नः पूर्वस्य च दः इति सूत्रस्य पूर्वोक्तरीत्या अर्थः न भवति किन्तु रेफदकाराभ्यां परीभूतस्य निष्ठा प्रत्यय संबंधी तकारस्य नकारादिषु भवति पूर्वस्य च दकारस्य नकारो भवति इत्यर्थः सिद्ध्यति तेन तीर्णः दृशतीर्णः इत्यत्रापि तीर् इत्यत्र धातु संबंधी रेफात्परस्य तकारस्यैव भवति न तु ततः पूर्वतरस्य दृशद् संबंधी दकारस्य वा धातु संबंधी तकारस्य वा न भवति इति सिद्ध्यति इत्युक्ते अत्र एकः अंशः अस्माभिः ज्ञातव्यः पूर्वम् एव अस्माभिः ज्ञातं तदादि तदन्तांशौ प्रत्ययग्रहण परिभाषा बोधितौ संयोगशिष्टौ न किन्तु पृथक् पृथक् प्रकारान्तरेण सिद्धौ तौ अंशौ इति इदानीं तत्र प्रत्ययग्रहणे च पंचम्याः इति परिभाषया तदन्तांशस्य निषेधेपि तदाद्यंशस्य उपस्थितिर्भवति प्रत्ययग्रहणे यस्मात् स्वेदस्तदादेस्तदन्तस्य ग्रहणम् इति परिभाषया तदाद्यंशस्य उपस्थितिः भवति तादृश तदादेः तदादि इत्यंशस्य पंचम्यन्ततया अत्र विपरिणामः तत्तत् सूत्रेषु तत्तद् विशेष्यानुसारेण तत्तत् संदर्भानुसारेण षष्ठ्यन्ततया वा पंचम्यन्ततया वा विपरिणामो भवति प्रकृते
पंचम्यन्ततया विपरिणामे रवाभ्याम् इति निष्ठा प्रत्ययोपस्थापित तदादेहे विशेषणं भवति। ततश्च तदन्तविधिः रेफदकारान्तात् निष्ठाविधानावध्यादेः निष्ठा यस्माद् विहितः तदादेः इत्यर्थः। रेफदकारान्तात् निष्ठाविधानावध्यादेः अवयवः यः रेफः दकारौ वा ताभ्यां परीभूतः यः निष्ठा प्रत्यय संबंधी तकारः तस्यैव नकारो भवति। पूर्वस्य निष्ठाविधानावध्यादेः अवयवस्य दकारस्यैव नकारो भवति। तेन भिन्नः छिन्नः इत्यादौ धातुदकारस्यैव नकारः एवं दुषत्तीर्णः इत्यादौ अपि निष्ठा प्रत्ययावयवतकारस्यैव नकारः न तु धातु संबन्धितकारस्य नकारादेश प्रसक्तिरेव नास्ति। कुतः निष्ठा प्रत्यय विधानावध्यादेः रेफदकारान्तात् परस्य निष्ठा प्रत्ययावयवतकारस्यैव नकारादेश विधानात् धातु तकारः निष्ठा प्रत्यय संबंधी तकारो न भवति इति कृत्वा तत्र नकारादेश प्रसक्तिरेव न भवति। एवं दृषत् शब्दे दकारस्यापि नकारादेश प्रसक्तिः नास्ति इति तत्र दोषवारणं दृषत्तीर्णः परिषत्तीर्णः इत्यादौ दोषवारणं भवति। एतत् परिभाषा स्वीकारे। एवञ्च एतदनुसारेण तत्र परिभाषाग्रन्थशेखरे उक्तं यत्र पञ्चम्यन्तात् परः प्रत्ययः कार्यान्तरविधानाय परिगृह्यते अर्थात् अनुद्यते तद्भिन्नस्थले प्रत्ययग्रहणं तदन्तविधेः प्रयोजनम् अथवा तदन्तविधेः प्रयोजकम् इति वार्तिकार्थः इति अर्थः तत्र स्वीकार्यः। उद्योत भाष्य प्रदीप व्याख्याने उद्योतेपि एवमेव अर्थः दत्तः नागेशेन। तत्र पंचम्यन्तात् परः प्रत्ययः कार्यान्तर विधानाय आश्रीयते इति उक्तं। तत्र तथा किमर्थं पंचम्यन्तात् परः प्रत्ययः यत्र वर्तते तत्र तदन्तविधिर्न भवति इत्येव वक्तुं शक्यते। तथा सति गुप्तिचिकिद्भ्यः सन् रुन्नेभ्यो नीप् इत्यादावपि पंचम्यन्तात् परेण प्रत्ययेन तदन्तविधिः न प्राप्यते इति वक्तुं शक्यते खलु इति शंका वर्तते। परन्तु तथा न भवति। कार्यान्तर विधानाय आश्रीयते इति तु फलितार्थः। तत्र संदर्भस्य परिशीलनेन अस्माकम् एवम् अर्थः लभ्यते। तो अन्यथा केवलं पंचम्यन्तात् परः प्रत्ययः यत्र श्रूयते तत्र तदन्तविधिर्न भवति इत्यर्थः उच्यते चेत् भवता कुत्र दोषः वक्तव्यः? रुन्नेभ्यो नीप् गुप्तिचिकिद्भ्यः सन् इत्यादावपि नीप् सन् पदेन तदन्तविधिः उपस्थाप्येत इति दोषो वक्तव्यः। परन्तु तथा न भवति। यतोहि तत्र प्रत्ययत्वं कदा लभ्यते? यदा सूत्रस्य अर्थः सम्पूर्णतया सिद्धो भवति तदा तेषां प्रत्ययत्वं सिद्ध्यति। तत्र सूत्रस्य अर्थवर्णने कर्तव्ये प्रत्ययः परश्च इत्यधिकारसूत्र इत्यादीनि तत्र सम्बध्यन्ते। न च गुप्तिचिकिद्भ्यः परतया सन् भवति, सः परतया भवति, प्रत्ययसंज्ञको भवति, एवं रुन्नेभ्यो नीप् इत्यादावपि। एवं यदा अर्थः स्वीक्रियते तदा एव तस्य प्रत्ययत्वज्ञानं भवति।
तावत्पर्यन्तं केवलं सूत्रार्थात् पराक् तत्र अस्माकं प्रत्ययत्वज्ञानं न भवति। अतः गुप्तिच्केभ्यः सन् ऋमेभ्यो ङीप् इत्यादौ केवलं प्रत्ययस्य विधानं यत्र तत्र परिभाषायाः प्रवृत्त्यवकाश एव नास्ति, विधानात् प्राक् प्रत्ययत्वस्यैव अप्रसिद्धत्वात् इति। अतः अर्थात् कुत्र इयं परिभाषा प्रवर्तते? पंचम्यन्तात् परः प्रत्ययः यत्र कार्यान्तरविधानाय अनुद्यते तत्रैव एषा परिभाषा तदन्तविधिं वारयति इति अर्थात् सिद्ध्यति। एवं अर्थात् सिद्ध एव अर्थः परिभाषेन्दुशेखरे कार्यान्तरविधानाय इति पदेन सूचितः। इदानीं परिभाषा स्वीकारे रदाभ्यां निष्ठातो नः पूर्वस्य च दः इत्यादि स्थले निष्ठापदेन तदन्तांशोपस्थितिर्न भवति, केवलं तदाद्यंशोपस्थितिरेव भवति। तदा तादृश तदाद्यंशः पूर्वत्रान्वेति रदाभ्याम् इति तदादेः इत्यस्य विशेषणं तत्र तदन्तविधिः रेफान्तात् दकारान्तात् निष्ठान्त तदादेः इत्यर्थः। परन्तु निष्ठा इति तु तदादेः इत्यस्य विशेषणं न भवति, निष्ठान्तात् तदादेः इत्यर्थः न भवति इत्ययम् अंशः अस्माभिः अत्र स्पष्टतया ज्ञातव्यः, ज्ञातश्च। एवम् अर्थस्वीकारादेव येङ्घ्रस्वात् सम्बुद्धेः इत्यत्रापि अभीष्टार्थः सिद्ध्यति। तत्र येङ्घ्रस्वात् सम्बुद्धेः इत्यत्र येङ्घ्रस्वात् इति पंचम्यन्तं पदं, सम्बुद्धेः इति प्रत्ययग्रहणम्, एकवचनं सम्बुद्धिः, संबोधने प्रथमायाः एकवचनं सम्बुद्धिसंज्ञं स्यात् इति तस्य सम्बुद्धिसंज्ञा वर्तते। अतः सम्बुद्धिः इत्युक्ते प्रत्यय एव। तथा च पंचम्यन्तात् परतया प्रत्ययस्य ग्रहणम् अस्ति इति कृत्वा अत्रापि प्रत्ययग्रहणे यस्मात् स विहितः इति परिभाषां बाधित्वा प्रत्ययग्रहणे च पंचम्याः इति परिभाषया तदाद्यंशमात्रोपस्थितिः भवति, न तु तदन्तांशस्य उपस्थितिः। तादृश तदादेः इत्यस्य येङ्घ्रस्वादिति विशेषणं भवति। तत्र यदा तदादेः इत्यस्य सम्बुद्ध्या उपस्थापितस्य तदादेः इत्यस्य येङ्घ्रस्वात् इति विशेषणं यदा क्रियते तदा येन विधिस्तदन्तस्य इति सूत्रेण तदन्तविधिर्भवति। तथा च एङन्तात् सम्बुद्धितदादेः, ह्रस्वान्तात् सम्बुद्धितदादेः परस्य सम्बुद्ध्यवयवस्य हलः लोपो भवति इत्यादिरूपेण तत्र अर्थः भवति। तेन इष्टसिद्धिः भवति। यदि एषा परिभाषा न स्यात् तदा तत्रापि प्रत्ययग्रहणपरिभाषया तदादितदन्तांशयोः उभयोरप्युपस्थितौ येङ्घ्रस्वाभ्यां परीभूतस्य सम्बुध्यन्त तदादेः अवयवस्य हलः लोपो भवति इति अनिष्टार्थः स्यात्, इष्टरूपं च न स्यात्। अतः अस्याः परिभाषायाः प्रयोजनं रदाभ्यां निष्ठातो नः पूर्वस्य च दः इति एवं येङ्घ्रस्वात् सम्बुद्धेः इत्यपि भवति। अत्र प्राचीनाः केचन वदन्ति प्रत्ययग्रहणे यस्मात् स विहितस्तदादेस्तदन्तस्य ग्रहणम् इति परिभाषा तदाद्यंशं तदन्तांशम् उभयं बोधयति। तौ द्वौ अंशावपि संयोगशिष्टौ प्रत्ययग्रहणे च पंचम्याः इति तदन्तांशस्य
यदा निषेधः तदा तदाद्यंशोऽपि न भवति। अतः प्रचयग्रहणे च पंचम्याः इति परिभाषा तदादि तदन्तांशयोः उभयोरपि निषेधिका इति वदन्ति, परन्तु तत्तु न युक्तं। यतः येदविधिस्तदन्तस्य इति सूत्रे तदन्तविधि प्रयोजन प्रतिपादनावसरे इयं परिभाषा उपन्यस्ता। तत्र तदाद्यंशस्य प्रसक्तिः अस्मिन् सन्दर्भे येदविधिस्तदन्तस्य इति सूत्र प्रयोजन प्रतिपादन सन्दर्भे तदाद्यंशस्य अवकाशः नास्ति। तदन्तांशः कुत्र भवति कुत्र न भवति इति निरूपणे अपञ्चम्याः प्रत्ययग्रहणं यत्र तत्र तदन्तांशो भवति, पंचम्याः परतया प्रत्ययग्रहणं यत्र तत्र तदन्तांशो न भवति इति प्रतिपादनेन तदन्तांश मात्रस्यैव निषेधः अस्माकं भासते। अतः तदन्तांशस्यैव निषेधिका एषा परिभाषा। तदाद्यंशमपि निषेधति इत्यत्र प्रमाणं किमपि नास्ति। अपि च संयोगशिष्टत्वं स्वीकृत्य तदादि तदन्तांशयोरुभयोरपि निषेधिका इति यदि स्वीक्रियते तदा दृशत्तीर्ण इत्यादौ पुनः दोषः तदवस्था एव भवति। प्राचीनोक्तरीत्या प्रत्ययग्रहणे च पंचम्याः इति परिभाषा तदादि तदन्तांशयोरुभयोरपि निषेधिका इति न स्वीकर्तव्यम्। तत्र तदन्तांश मात्रस्यैव निषेधिका एषा परिभाषा। येदविधिस्तदन्तस्य इति सूत्रभाष्य संदर्भ परिशीलने अयमंशः सम्यक् ज्ञायते। अतः तत्र तदाद्यंश अनुपस्थितौ प्रमाणाभावात् तत्र प्रत्ययग्रहणेन अर्थात् पंचम्यन्तात् परतया प्रत्ययस्य ग्रहणं यत्र तत्र तदन्तांश अनुपस्थितावपि प्रत्ययग्रहणे यस्मात् सविहितस्तदादेस्तदन्तस्य ग्रहणम् इति परिभाषया एकदेशभूतः तदाद्यंशः तत्र उपतिष्ठते एव। तेन येन ह्रस्वात् सम्बुद्धेः इत्यत्र येनन्तात् ह्रस्वान्तात् सम्बुद्धितदादेः इत्यादि रूपेण अर्थः तत्र वर्णनीयः। कौमुदीकारेण यथा उक्तं सम्बुद्ध्याक्षिप्तस्य अंगस्य एङ्घ्रस्वाभ्यां विशेषणान्नेह हे कतरत्कुलेति इति तत्तु न समीचीनं। तत्र सम्बुद्ध्या यदि अंगम् आक्षिप्यते आक्षिप्तस्य अर्थस्य शाब्दबोधे अन्वयः स्वीकर्तुं न शक्यते। न हि शाब्दम् अशाब्देनान्वेति इति न्यायात्। अतः एवं रूपेणैव इत्युक्ते प्रत्ययग्रहणेन तदाद्यंशस्य उपस्थितौ तदादेः इत्येतत् प्रति हेङ्घ्रस्वौ विशेषणं भवतः तेन तदन्तांशोपस्थितौ एङन्तात् ह्रस्वान्तात् सम्बुद्धितदादेः इत्येवं रूपेण अर्थः सिद्ध्यति। एवं रदाभ्यां निष्ठातो नः पूर्वस्य जदः इत्यत्रापि निष्ठा तदादेः रेफदकारान्तात् निष्ठा तदादेः रेफदकारान्तात् परस्य निष्ठातकारस्य नकारः तस्मात् पूर्वस्य निष्ठा तदादेः दकारस्य नकारः इत्येवं रूपेणैव तत्र दोषः वारणीयः इति अस्माकं व्यवस्था सिद्ध्यति।
एवं सति इदानीम् अपरा शंका अस्माकं जायते मनसि स्यतासील् लृलुपोः इत्यादौ दोषः भवति तत्र पंचम्यन्तात् परः प्रत्ययः सूत्रे न गृहीतः लृलुपोः इति सप्तमी स्यतासि इति विधेयौ प्रत्ययौ इदानीं पंचम्यन्तात् परत्वाभावात् लृलुटोः इत्यस्य प्रत्ययग्रहण परिभाषया तदादि तदन्तांशयोः उभयोः उपस्थितौ लृलुडन्ते लृडन्ते लृड्विधानावध्यादौ लुडन्ते लुड्विधानावध्यादौ च परे धातोः स्यतासि स्तः इति अर्थः स्यात् तथा च यत्र धातोः परतया लृडन्त तदादि शब्दस्वरूपं परतया लभ्यते तत्रैव स्यात् परन्तु इष्टस्थले न स्यात् इत्येवम् अनिष्टार्थ प्रसंगः इति शंका वर्तते तदर्थं समाधानम् उच्यते मूले तत्र लृलुटोः इति सप्तमी तेन तस्मिन् निर्दिष्टे पूर्वस्येति परिभाषा सहकारेण परयोः इत्यर्थः स्वीकार्यः लृलुटोः परयोः इति तदा यदा परयोः इति तत्र स्वीक्रियते कस्मात् परयोः इति अवध्याकांक्षा नियततया भवति तथा सति तत्र पूर्वस्मात् अनुवृत्त धातोः इत्यस्य आवृत्त्या वा अर्थाद्वा पंचम्यन्ततां कृत्वा अन्वयः स्वीकर्तव्यः धातोः लृलुटोः परयोः धातोः स्यतासि भवतः इति अर्थात् एवं यत्र नियतावध्याकांक्षा वर्तते तत्र पंचम्यन्तम् आवृत्त्या वा अर्थाद्वा तत्र स्थितप्रायमेव भवति इति कृत्वा पंचम्यन्तात् परतया प्रत्ययस्य ग्रहणं वर्तते इति तत्र तादृश अनिष्टार्थ प्रसंगः नैव भवति इष्टरूपसिद्धिश्च भवति तथा च लृलुड्विधानावध्यादेः धातोः लृलुटोः परयोः स्यतासि स्तः इत्येव तत्र अर्थः सिद्ध्यति अतः तत्र कोऽपि दोषः न भवति इति तस्य अर्थः इदानीं हल्न्याभ्यो दीर्घात् सुदिस्य प्रोक्तं खलु इति सूत्रेपि हल्न्याप् इति पंचम्यन्तात् परतया नास्ति अतः तत्र तदादि तदन्तांशः यदि न भवति हल्न्याभ्यो दीर्घात् सुतिसि अप्रोक्तं खलु इति सुतिसि इत्यनेन सुतिसि इति तु पंचम्यन्तात् परतया प्रत्ययग्रहणं भवति अतः तेन तदाद्यंश मात्रस्य उपस्थितिः तादृश तदादेः इत्यस्य हल्न्याब् इति विशेषणं ततश्च हलन्तात् नियन्तात् आबन्तात् सुतिसि तदादेः परं सुतिसीत्येतदप्रोक्तं हल् लुप्यते इत्यर्थः सिद्ध्यति तेन रमा गौरी इत्यादौ सुप्रत्ययस्य लोपः सिद्ध्यति परन्तु तत्र अन्या शंका वर्तते बहुश्रेयसी इत्यत्रापि अनेन सूत्रेण सुलोपः अपेक्षितः परन्तु तत्र श्रेयसी इति नियन्तं नियन्तात्पर सुतिसि सुप्रत्ययः नास्ति परन्तु नियन्तान्तात् पर सुप्रत्ययः अस्ति अतः अत्र कथं सुलोपः इति तत्र समाधानमुच्यते अत्र हल्न्याब् इत्यत्र एवं नियत अवध्याकांक्षायाः अभावात् तत्र
न्यावंशे प्रचयग्रह परिभाषया एकः तदन्तांशः भवति इत्युक्ते नियन्तं तदादि न्याबन्तं यत्तदादि इति एकः अर्थः। अनन्तरं सुतिसि इत्यनेन उपस्थापित तदादेः इत्यंशस्य न्यन्तादिति विशेषणं पुनः तदन्तविधिः। तथा च न्याबन्तं यत्तदादि तदन्तं यत् सुतिसि तदादि तस्मात् परं सुतिसि इत्येतदपुक्तं हल् लुप्यते इति तस्य अर्थो भवति। तथा च बहुश्रेयसी इत्यत्र नीब्विधानावध्यादि यत् तदन्तम् इत्युक्ते श्रेयसी इति, तदन्तं यत् सुदिसि विधानावध्यादि इत्युक्ते बहुश्रेयसी इति। तस्मात् परस्य सोः अनेन लोपो भवत्येवेति कृत्वा अत्र दोषो न भवति। न्याब् इत्यत्र प्रत्ययग्रहण परिभाषा प्रवर्तते। तत्र यथा शतासील् लृलुटोः इत्यत्र लृलुटोः परयोः कस्मात् परयोः इति यथा आकांक्षा, तथा न्याप् इत्यत्र कस्मात् परयोः न्यापोः इति तथा नियततया आकांक्षा नास्ति इति कृत्वा अत्र न्यावंशे प्रत्ययग्रहण परिभाषा न प्रवर्तते। अतः प्रत्ययग्रहण परिभाषा इत्युक्ते प्रत्ययग्रहणे चापञ्चम्याः इति परिभाषा न प्रवर्तते। ततश्च प्रत्ययग्रहणे यस्मात् सभीतस्तदादेस्तदन्तस्य ग्रहणम् इति परिभाषया तदादितदन्तांशोपस्थितिः भवत्येव। अनन्तरं सुतिसीति उपस्थापित तदादेः इदं विशेषणं भवति, द्वितीयतदन्तविधिरपि भवति। ततश्च बहुश्रेयसी इत्यादि इष्टसिद्धिर्भवत्येवेति न कोऽपि दोषः इति तत्राप्युक्तम्। एवं सुपि च इत्यादावपि सुपि अतः अङ्गस्य अतोऽङ्गस्य अदन्तस्य अङ्गस्य सुपि परे दीर्घः स्यात्, येनादौ सुपि परे दीर्घः स्यात् रामाय इत्यादि इत्यरूपम् उदाहरणम्। अत्रापि अस्मात् परतया प्रत्ययग्रहणं नास्ति, पंचम्यन्तात् परतया प्रत्ययग्रहणं नास्ति। अतः प्रत्ययग्रहण परिभाषया तदादितदन्तांशोपस्थितौ सुब्विधानावध्यादौ सुबन्ते शब्दस्वरूपे परे अदन्तस्याङ्गस्य दीर्घः स्यात् इत्यर्थः स्यात्। ततश्च रामाय इत्यादौ सुबन्त तदादेः शब्दस्वरूपस्य परत्वाभावात् दीर्घो न स्यात् इति शंका। तत्र इदमेव समाधानं वक्तुं शक्यते। सुपि परे इत्युक्ते अवश्यम् अवध्याकांक्षा भवति। अतः अङ्गस्य इत्येव अर्थात् आवृत्या वा पञ्चम्यन्ततां स्वीकृत्य अङ्गात् अदन्तादङ्गात् सुपि ययादौ सुपि परे अदन्तस्याङ्गस्य दीर्घः स्यात् इत्यर्थः भवति। तेन पंचम्यन्तात् परतया प्रत्ययग्रहणं भवति इति कृत्वा अत्रापि दोषो न भवति इत्येव सिद्ध्यति। अपि च यस्मात् प्रत्ययविधिस्तदादि प्रत्ययेऽङ्गम् इत्यत्र वाक्यद्वयं कृतं तत् पूर्वपरिभाषायाम् अस्माभिः दृष्टं। यस्मात् प्रत्ययविधिस्तदादि प्रत्यये इति एकं वाक्यम्, अङ्गम् इति अपरं वाक्यम्। अङ्गम् इति वाक्ये पुनः यस्मात् प्रत्ययविधिस्तदादि प्रत्यये इति अनुवर्तते। यस्मात् प्रत्ययविधिः तदादिशब्दस्वरूपं तस्मिन् प्रत्यये परे अङ्गसंज्ञं भवति इति तत्र प्रत्ययग्रहणं वस्तवे प्रत्यये इति। तत्रापि तदन्तविधौ तदादि तदन्तांशयोः उभयोः उपस्थितौ प्रत्ययान्ते परे इत्यर्थः स्यात्। ततश्च प्रत्ययान्ते परे एव पूर्वस्य अङ्गसंज्ञा भवति, परन्तु तम् नेष्टं प्रत्यये परे एव अङ्गसंज्ञा इष्टा तच्च न स्यात्। अतः तत्र किं क्रियते, केवलं प्रत्यये परे एव पूर्वस्य अङ्गसंज्ञा इति अस्माभिः स्वीकृता। अतश्च इदानीं सुपि च इत्यत्र अदन्तस्य अङ्गस्य
सुपिपरे इत्युक्ते केवलं तत्र सुबन्ते इत्यर्थः न स्वीकर्तुं शक्यते, केवलं सुपः स्वरूपस्यैव ग्रहणम्। अतः ययादौ सुपिपरे इत्येव अर्थः स्वीकार्यः, न तु ययन्ते स्वसुबन्त तदादौ, ययादौ सुबन्त तदादौ शब्दस्वरूपे परे इत्यर्थः न स्वीकार्यः पूर्वोक्त युक्तिद्वयेन। अत्र प्रमाणम् उत्तमैकाभ्याञ्च इति सूत्रकार निर्देशोपि प्रमाणम्। यदि सुपिच इत्यत्र सुबन्त तदादौ परे अदन्तस्याङ्गस्य दीर्घः इति एव अर्थः यदि सूत्रकारस्य अभिमतः, तदा उत्तमैक शब्दात् भ्यां प्रत्यये परे सुपिच इति सूत्रेण दीर्घे कृते दीर्घं कृत्वा उत्तमैकाभ्याञ्च इति निर्देशः कृतः। परन्तु इदानीं तत्र सुबन्त तदादि शब्दस्वरूपं परं नास्ति इति कृत्वा दीर्घस्यैव प्रसक्ति अभावात् पाणिनिना तत्र दीर्घं कृत्वा प्रयोगः असङ्गतः स्यात्। अतः एतत् प्रयोगानुसारेण ज्ञायते एतादृश यत्र सप्तम्यन्ततया निमित्ततया सप्तम्यन्तपदेन प्रत्ययस्य ग्रहणं तत्रापि प्रत्ययग्रहण परिभाषया तदन्तांशोपस्थितिर्न भवति, किन्तु तदादेः इत्यंशस्यैव उपस्थितिः। तदादेः इत्यंशस्य तु पूर्वत्र विद्यमानं शब्दस्वरूपं विशेषणं भवति। प्रकृते सुपिच इति सूत्रे ययादौ सुपिपरे अदन्तस्याङ्गस्य सुविधानावध्यादेः दीर्घः इत्यर्थः, तेन इष्टसिद्धिर्भवति इति सर्वोप्यंशः दोषरहित एव सर्वाण्यपि इमानि फलानि सिद्ध्यन्ति इति। अपि च इयं परिभाषा वाचनिकी परिभाषा न च ज्ञापक सिद्धा नापि लोकन्याय सिद्धा, किन्तु वाचनिकी एषा परिभाषा। तत्र येन विधिस्तदन्तस्य इति सूत्रे वचन रूपेण पठिता। तत्र येन विधिस्तदन्तस्य इति सूत्रस्य सूत्रेण तदन्तविधि बोधनस्य फलं किं कुत्र कुत्र इति निरूप्य तत्प्रसंगे प्रत्ययग्रहणञ्च पंचम्याः इति वार्तिकारेण उक्तम्। तस्य फलीभूतार्थ एव प्रत्ययग्रहणे च पंचम्याः इति परिभाषा। तत्र अपंचम्याः किं दृशत्तीर्णः परिषत्तीर्णः अथवा दृशत्तीर्णा परिषत्तीर्णा इति तत्र उक्तम्। तेन तत्र पंचम्यन्तात् परतया यत्र प्रत्ययः गृह्यते तत्र तदन्तविधिर्नास्ति, केवलं तदाद्यंश एव इति भाष्ये सूचितम्। तत्र कैयटव्याख्याने च स्पष्टतया अयं यत्र पंचम्यन्तात् परः प्रत्ययः कार्यान्तरविधानाय आश्रियते तत्र तदन्तांशो न भवति, किन्तु तदाद्यंश एव इत्याद्यर्थः कैयटेऽपि स्पष्टतया प्रतिपादितः। अतः एवं रीत्या प्रत्ययग्रहणे च पंचम्याः इति परिभाषायाः सम्बन्धे केचन विषयाः परिभाषेन्दुशेखरे प्रतिपादिताः अत्र अस्माभिः विस्तरेण अस्माभिः ज्ञाताः इति अत्र उपसंहारः क्रियते। अनन्तरपरिभाषाविषयः अनन्तरपाठे अस्माभिः प्रस्तूयते। धन्यवादाः।